शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम्। सरल संस्कृत गीताश्रवणाय सर्वेषां स्वागतम्। वयमिदानीं भगवद्गीतायाः दशम अध्यायं पठामः। दशमाध्याये षोडश श्लोकाः पठिताः अस्माभिः। षोडश श्लोकः एवमासीत्: वक्तुमर्हस्यशेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमास्त्वं व्याप्य तिष्ठसीति। तव विभूतयः सर्वत्र वर्तन्ते, परन्तु काः ता विभूतयः इति सम्यक् अहं न जानामि, इति कारणात् त्वमेव वद, त्वमेव वद इति अर्जुनः, अर्जुनस्य प्रश्नाः सन्ति अत्र। अत्र श्रीकृष्णेन किमुक्तं? सप्तमश्लोके एवम् उक्तमासीत्: एतां विभूतिं योगञ्च इति उक्तवान् खलु, एतां विभूतिं योगञ्च, विभूतिं योगञ्च मम यो वेत्ति तत्त्वतः। यः साधकः अथवा यः ज्ञानी वा कश्चित् वा, ज्ञानी न, साधकः एव, यः कश्चित् साधकः मम विभूतिं वेत्ति मम योगञ्च वेत्ति, सः अविकम्पेन योगेन युज्यते। अविकम्पः योगः इत्युक्ते अनन्यभक्ति, अनन्यभक्तियुक्तः भविष्यति इति। यस्य ज्ञानं भवति ज्ञानेन एव अस्माकं दृढः भक्तिः भवति इति खलु खलु अत्र विषयः। यदि ज्ञानं नास्ति चेत् किञ्चिदिव ज्ञानं न, शास्त्रज्ञानं वा किमपि ज्ञानं नास्ति चेत् भक्तिः सम्यक् न सिद्ध्यति। यदि ज्ञानं भवति तदा भक्तिः अपि सिद्ध्यति। अत एव किञ्चिदिव वेदान्तशास्त्रस्य ज्ञानम् अवसरं, भक्तिशास्त्रस्य ज्ञानम् अवसरं। नारदभक्तिसूत्राणि पठनीयानि सन्ति, कर्मयोगविषये किञ्चित् पठनीयमस्ति। अतः ज्ञानं यदि यत्किञ्चित् शास्त्रविषये प्रवेशः वर्तते चेत् भक्तिः सम्यक् भवति। अत्र श्रीकृष्णेन किमुक्तं? ये जन यः साधकः मम विभूतिं च योगं च जानाति। विभूतिर्नाम का? विभूति इत्युक्ते विविधरूपेण भवनं, विस्तारः इत्युक्तवान्, मम विस्तारम् इति श्रीकृष्णः उक्तवान्। विभूतिः इत्युक्ते मम सर्वात्मकत्वं विस्तारमिति, सर्वात्मकत्वं विस्तारञ्च, अर्थात् अनेकेषु रूपेषु, अनेकेषु रूपेषु भवनम्। एवमेव योगं, योगं नाम किं? शक्तिः। योगं नाम सा शक्तिः, सामर्थ्यं, सर्वज्ञत्वं, सर्वेश्वरत्वम् इत्यादि। न केवलं तत्, तद्घटनसामर्थ्यं, बहुरूपेषु भवनसामर्थ्यमिति। बहुषु रूपेषु एक एव परमात्मा बहुरूपेषु भवति खलु, तत् सामर्थ्यम् अथवा सा शक्तिः। सा शक्तिः कीदृशी शक्तिः इत्युक्ते का शक्तिः? परमात्मनि का शक्तिः वर्तते इत्युक्ते मायाशक्तिः एव, मायाशक्तिः एव अत्र योगशब्देन सूच्यते। मम विभूतिञ्च योगञ्च इति, योगः अर्थात् शक्तिः अस्मिन् अध्याये, अत्र अस्मिन् सन्दर्भे, अस्मिन् श्लोके, अस्मिन् श्लोके, न केवलम् अस्मिन् श्लोके परन्तु अन्यश्लोकेष्वपि अर्जुनः अपि यस्मिन्नर्थे श्रीकृष्णः विभूतिं योगम् इति पदद्वयम् उपयुक्तवान्, तस्मिन्नेव अर्थे अर्जुनः अपि प्रश्नान् पृच्छति। अर्जुनस्य प्रश्नाः अपि तत्रैव तमर्थमेव, तम् एव अर्थं स्वीकृत्य अर्जुनः अपि प्रश्नान् पृच्छति। एवमस्ति, अनन्तरश्लोके अपि श्रीकृष्ण अर्जुनः एवमेव पृच्छति: अहं कथं विद्यां? तव विभूतयः अनेकास्सन्ति, त्वमेव वद, त्वमेव वद येन साधकः, अहं साधकः ध्यातुं शक्नोमि, ध्यानं कर्तुं शक्नोमि, ताः विभूतयः मनसि निधाय ध्यानं कर्तुं शक्नोमि इति अर्जुनस्य प्रश्नः। सप्तदशश्लोकः, श्लोकं पठतु श्रीनिवास। तथैव च: कथं विद्यावहं योगिं स्वां सदा परिचिन्तयन्, केषु केषु च भावेषु चिन्त्योऽसि भगवन् मया। कथं विद्याम् अहं योगिन्, हे योगिन् इति सम्बोधनं, त्वां सदा परिचिन्तयन्, केषु केषु च भावेषु चिन्त्यः असि भगवन्, हे भगवन् इति पुनः सम्बोधनं, हे भगवन् मया केषु केषु भावेषु चिन्त्योऽसि इति। अहं त्वां कथं विद्यां, सदा परिचिन्तयन्, सर्वदा तव विषये चिन्तयन्, ध्यायन्, परिचिन्तयन् इत्युक्ते ध्यायन्,
सम्यक् ध्यायन् परि इति उपसर्गः अपि वर्तते खलु, परिचिन्तय परिचिन्तनं चिन्तनं परिचिन्तनं, प्रश्नः परिप्रश्नः परिप्रश्नेन इति अपि वर्तते खलु, परिप्रश्नः पुनः पुनः सम्यक् बहुविधप्रश्नाः सन्ति परिप्रश्नः इत्युक्ते, एवमेव परिचिन्तनम् इत्युक्ते बहु बहुषु मार्गेषु चिन्तनम्, अर्थात् किमपि ध्येयं वस्तु वर्तते चेत् तद्विषये साङ्गोपाङ्गविधानेन इति वदामः खलु, साङ्ग उपाङ्ग इत्युक्ते तस्य अङ्गानि कानि उपाङ्गानि कानि इति सर्वाणि ज्ञात्वा उपासनं कुर्मः खलु, एवं परिचिन्तयन् अहं त्वां परिचिन्तयन् कथमहं विद्यां, विद्याम् इत्युक्ते कथमहं जानीयां, कथं त्वाम् अहं जानीयां, योगिन् हे योगिन्, योगिन् शब्दस्य अर्थः कः, हे योगः अस्य अस्ति इति योगी, योगिन् इति सम्बोधनं, योगः अस्य अस्ति इति योगी, योगशब्दस्य अर्थः कः इदानीमेव अस्माभिः ज्ञातं खलु, अस्मिन् अध्याये सप्तमश्लोके श्रीकृष्णः किम् उक्तवान्, मम विभूतिं योगं च इति उक्तवान् खलु, विभूति इत्युक्ते तत् विस्तारः, योगः इत्युक्ते तद् विस्तरणसामर्थ्यम् अथवा मायाशक्तिः इति, एवं शक्तिः एका एव भवति, शक्तिः सर्वदा भवति, शक्तिः इत्युक्ते मायाशक्तिः, भगवतः मायाशक्तिः सर्वदा एव भवति, न तु एकस्मिन् काले भवति अन्यस्मिन् काले न भवति इति न, कृतयुगे अपि अस्ति, त्रेतायुगे अपि अस्ति, द्वापरयुगे अस्ति, कलियुगे अपि अस्ति, एवं सर्वदा भविष्यति, अस्मिन् कल्पे वर्तते, पूर्वकल्पेषु अपि आसीत् इत्येवं मायाशक्तिः सर्वदा वर्तते, परन्तु रामः कस्मिंश्चित् कल्पे एव वर्तते, कृष्णः इत्युक्ते कस्मिंश्चित् कल्पे एव वर्तते, एवं रूपाणि अनेकानि भवन्ति, रूपाणि अनित्यानि भवन्ति, परन्तु रूपाणि इत्युक्ते विभूतयः, विभूतयः अनित्याः, परन्तु ध्येयः ध्यानाय उपयुक्ताः एव, अर्थात् तानि सर्वाणि आलम्बनानि भवन्ति, ध्यानसमये कश्चित् किमपि आलम्बनं स्वीकृत्य ध्यानं कुर्मः खलु, अर्थात् हनुमतः ध्यानं वा कस्यचित् अन्यदेवस्य वा ध्यानं वा अथवा तत् अस्माकं कुलदेवतायाः ध्यानं वा इत्येवं ध्यानसमये किमपि आलम्बनम् अस्माकं पुरतः निधाय एव वयं ध्यानं कुर्मः, तत्र आलम्बनानि सर्वाण्यपि अनित्यानि एव, एकस्मिन् काले आसन् परन्तु तत्रैव भगवतः रूपं वयं भगवतः तत्त्वं वयं तत्र आरोप्य अथवा अध्यस्य वयं ध्यानं कुर्मः, एवं भवति खलु ध्यानम् इत्युक्ते, अतः शक्तिः एका एव भवति, मायाशक्तिः एका एव भवति, सर्वदा भवति, परन्तु विभूतयः अनेकाः भवन्ति इति अत्र विषयः, शक्तिः इत्युक्ते तत् किमपि निर्गुणमेव भवति, शक्तिः भगवान् चैतन्यं, चैतन्ये प्रकटन शक्तिः, तत् निराकारं भवति, परन्तु आकार नामरूप युक्तानि सर्वाणि रूपाणि खलु, नामरूपयुक्तानि सर्वाणि आलम्बनानि ध्येयवस्तूनि यद् इदानीं श्रीकृष्णः वदति खलु, तानि ध्येयवस्तूनि सर्वाण्यपि नामरूपयुक्तानि एव, नामरूपयुक्तानि एवम् अस्ति, सोपाधिक इति वदामः, निरुपाधिक सोपाधिक इति वदामः, तास्सर्वाः अपि उपाधयः इति, एवम् अत्र विषयं किं, हे योगिन्, योगः अस्यास्ति इति योगी इति, योगी निरतिशय ऐश्वर्यशक्तिः इति शङ्कराचार्याः वदन्ति, शङ्कराचार्याः अपि एवं वदन्ति, मधुसूदनसरस्वती अपि योगः निरतिशय ऐश्वर्यशक्तिः इति मधुसूदनसरस्वतिः अपि वदति, त्वां सदा परिचिन्तयन् सम्यक् ध्यानं कुर्वन् अहं केषु केषु वस्तुषु, भावः इत्युक्ते वस्तु अथवा केषु केषु रूपेषु अथवा केषु केषु पदार्थेषु, शङ्कराचार्याः केषु केषु पदार्थेषु विस्तरेणात्मनो योगं कथं विद्यामहं योगिन्, शङ्कराचार्याः अत्र किमपि न लिखितवन्तः, वस्तुषु इत्येव लिखितवन्तः, तदा मधुसूदनसरस्वतिः मद्विभूतिषु केषु केषु भावेषु चेतन अचेतनात्मकेषु वस्तुषु तद्विभूतिभूतेषु चेतन अचेतनात्मकेषु वस्तुषु कानिचन चेतनानि सन्ति कानिचन अचेतनानि भवन्ति, यथा पृथिवी अपि भगवतः विभूतिः एव, एवमेव अन्ये बहूनि अचेतनानि सन्ति खलु, एवम् अचेतनानि सन्ति चेतनान्यपि सन्ति, एवम् अनेकानि आलम्बनानि सन्ति खलु,
अस्माकं सृष्ट्याम् अनेकानि आलम्बनानि सन्ति, अतः केषु केषु भावेषु आलम्बन किमं किं रूपं स्वीकृत्य किं वस्तु आलम्बनरूपेण स्वीकृत्य अहं ध्यानं कर्तुं शक्नोमि इति अत्र विषयः. कुत्र कुत्र तव विशेषेण अभिव्यक्तिः विशेषेण तव प्रकटनम् अथवा अभिव्यक्तिः केषु केषु भावेषु वर्तते, तान् अहं विचिन्त्य अहं यत् मम रोचक मम रुचिः यत्र यत्र वर्तते तत् अहं स्वीकृत्य अहं ध्यातुं शक्नोमि इति. केषु केषु भावेषु चिन्त्यः असि, चिन्त्यः इत्युक्ते ध्येयः. अत्र विषयः एवमस्ति, भगवान् सर्वत्र सर्वत्र अस्ति इत्युक्ते सर्वं सर्वं कल्विदं ब्रह्म इति यद्यद्वयं पश्यामः तत् सर्वं ब्रह्मणि आभासः एव, ब्रह्मणि एव तत्र अध्यस्थमस्ति इति वयं जानीमः परमार्थदृष्ट्या एवमस्ति. परन्तु सर्वत्र भगवान् अस्ति इति किमपि वस्तु स्वीकृत्य किमपि लेखिकां स्वीकृत्य वा अथवा मम अङ्गुलीं स्वीकृत्य वा अत्र ध्यानं कर्तुम् इच्छामि चेत् सम्यक् तत् हास्यास्पदं भवति. अत एव उत्कृष्टं स्थानं यद्भवति, उत्कृष्टं वस्तु यद्भवति, ओ इदम् उत्कृष्टं वस्तु, सूर्यः चन्द्रः अथवा नक्षत्राणि सन्ति अथवा आकाशः एव वर्तते, एवम् अनेक वायुदेवः इति, वायुः इत्युक्ते महान् वायुः, वायुशक्तिः तत्र महान् शक्तिः, टोर्नाडो इति पश्यामः इदानीं वयम्, एवं वायुः, एतानि सर्वाण्यपि भगवतः विभूतयः, एताः सर्वाः अपि भगवतः विभूतयः इति वयं किमपि उत्कृष्टं वस्तु स्वीकृत्य एव ध्यानं कर्तुं शक्नुमः, न तु किमपि निकृष्टं वस्तु अङ्गुली वा लेखिनी वा स्वीकृत्य कर्तुं न शक्नुमः. अत एव उत्तमानि रूपाणि कानि कानि सन्ति तानि कृपया वदतु इति श्रीकृष्णः इति अर्जुनः श्रीकृष्णं पृच्छति. अनन्तरश्लोकं पठतु श्रीनिवास विस्तरेण. तथैव विस्तरेणात्मनो योगं विभूतिं च जनार्दना को यः कथयः तृप्तिर्हि शृण्वतो नास्ति मे मृतम्. विस्तरेण आत्मनः योगं विभूतिं च जनार्दन भूयः कथय तृप्तिः हि शृण्वतः नास्ति मे अमृतम् इति. अत्र वयं वाक्यद्वयं द्रष्टुं शक्नुमः, आत्मनः योगं विभूतिञ्च हे जनार्दन भूयः कथय, भूयः इत्युक्ते पुनः, हे जनार्दन पुनः कथय, किं विस्तरेण विस्तरेण कथय, आत्मनः योगञ्च आत्मनः विभूतिञ्च पुनः कथय इति एकं वाक्यं. यस्मात् इतः प्रागेव उक्तं खलु, पुनः कथं वक्तव्यम् इत्युक्ते यस्मात् हि तृप्ति तृप्तिर्हि इति वर्तते खलु, हि इत्युक्ते यस्मात् यतः यस्मात् कारणात् तव अमृततुल्यं वाक्यं शृण्वतः मे तृप्तिः नास्ति इति. अहं तव अमृततुल्यं वाक्यं शृणोमि इदानीं, तव अमृततुल्यानि वचनानि अहं शृण्वन् अस्मि, मम तृप्तिः नास्ति, मम तृप्तिः नास्ति. यस्मिन् विषये अस्माकं रुचिः वर्तते तत् इतोपि किञ्चित् प्राप्तव्यम्, इतोपि प्राप्तव्यम्, इतोपि खादितव्यं वा, इतोपि पातव्यं वा इति अस्माकं मनः वर्तते. परन्तु भोजनविषये किम् अस्ति, भोजनविषये तत्र कुक्षिः वर्तते खलु, अस्माकं कुक्षिः, तस्या सीमा वर्तते, तस्य परिमितिः वर्तते, यावत् परिमितिः वर्तते तावत् एव, तावान् एव वयं तावत् भोजनमेव वयं खादितुं शक्नुमः. परन्तु श्रवणसमये श्रवणसमये तत्र तृप्तिः एव न भवति. भगवतः विषये यदा सम्यक् श्रवणं सिद्ध्यति तदा श्रवणसमये ततोप्यधिकं श्रोतुमेव अस्माकं शक्तिः भवति. श्रीमद्भागवते अपि एकं वाक्यं वर्तते, भगवान् श्रोत्रेन्द्रियद्वारेण मनुष्यं प्रविशति इति. श्रोत्रेन्द्रियद्वारेण, न तु नेत्रद्वारेण अथवा किमपि. इदानीं पुरातनकाले वयं शृणुमः, इदानीं वयं पुस्तकानि पश्यामः, पूर्वस्मिन् काले पुस्तकानि न आसन् खलु, पुस्तकानि अतीव विरलानि आसन्, अत एव गुरोः समीपं गत्वा गुरोः वचनानि शृण्वन्तः जनाः शृण्वन्तः आसन् जनाः. अतः श्रोत्रेन्द्रियद्वारा एव भगवान् प्रविशति, भगवान् श्रोतव्य श्रोत्रे श्रवणेन ज्ञातव्यः इति. श्रवणेन अर्थात्
न केवलं वेदान् पुराणानां श्रवणम् अपि तु वेदान्तवाक्यानामपि श्रवणं श्रवणेन एव यदा आचार्यः सम्यक् विवृणोति सम्यक् वेदान्तवाक्यानां विवरणम् अस्माकं पुरतः उपस्थापयति तदा अस्माकं किञ्चिदिव अवगतं भवति यदा अवगतं भवति तदानीमेव प्रीतिः जायते यावत्पर्यन्तम् अवगतिः न भवति तावत्पर्यन्तं प्रीतिः न भवति अत एव श्रीकृष्ण अर्जुनः वदति तृप्तिः यदा अहं मम तृप्तिः नास्ति अहं शृण्वन्नस्मि मम तृप्तिः नास्ति अत एव पुनः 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 वद यद्यपि त्वया सप्तमाध्याये यत्किञ्चित् उक्तं नवमाध्याये अध्याये अपि यत्किञ्चित् उक्तं अहं सर्वस्य प्रभवः इत्येवं पूर्वाध्यायेषु अपि उक्तं परन्तु विस्तरेण अहं श्रोतुं शक्नोमि विस्तरेण आत्मनो योगम् आत्मनः योगम् इत्युक्ते तव योग योगशब्दस्य इदानीमेव वयं श्रुतवन्तः खलु योगः इत्युक्ते मायाशक्तिः प्रकटनशक्तिः आविर्भवनशक्तिः इत्येवम् इदानीं आत्मनः योगं तव योगम् अथवा परमात्मनः योगम् इत्यपि वयं ज्ञातुं शक्नुमः परमात्मनः परमात्मचैतन्यस्य इत्यपि ज्ञातुं शक्नुमः परन्तु अत्र वाक्यबलेन किं तव आत्मनः शक्तिमिति त्वम् आत्मनः विभूतिः वद इति योगं विभूतिं च विभूतिकं विभूतिं विस्तारं तव सर्वात्मकत्वं तत्सर्वमपि हे जनार्दन जनार्दनशब्दस्यापि अत्र काचित् व्याख्या दृश्यते जनान् अर्दयति इति जनार्दनः इति शङ्कराचार्याणां भाष्ये अस्ति आत्मनोयोगम् अत्र जनार्दन हे जनार्दन किम् असुराणां नरकादिगमयितृत्वात् सम्पूर्णं वाक्यमेवमस्ति असुराणां देवप्रतिपक्षभूतानां जनानां नरकादिगमयितृत्वात् इति अस्ति किं करोति राक्षसान् नरकं गमयति नरकं प्रति प्रेषयति इति असुरान् नरकं प्रति प्रेषयति जनार्दनः अथवा जनान् अर्दयति इति जनार्दनः जनान् अर्दयति इत्युक्ते पीडयति उत्तमान् जनान् न पीडयति अधमान् जनान् एव पीडयति अथवा उत्तमान् जनानपि पीडयति इति स्वीकरणीयं चेत् किं वक्तव्यं कर्मफलदानेन पीडयति इति शङ्कराचार्यैः कुत्रचित् उक्तं किं कर्मफलदानेन जनान् अर्दयति कर्मफलं पुण्यम् अस्ति चेदपि तत् सा पीडा एव भवति पुण्यं फलमपि पीडा एव भवति तस्मात् कारणात् पुनः जन्म पुनर्जन्म कारणं भवति खलु अत एव यावत्पर्यन्तं पुनर्जन्म वर्तते तावत्पर्यन्तं दुःखानि भवन्ति एव इति खलु अतः जन पुण्य कर्मफलदानेन सर्वान् जनान् पीडयति असुरान् तु नरकं प्रेषयति इत्येव अथवा अर्ध्यते प्रार्थ्यते जनैः इति जनार्दनः इति जनैः अर्ध्यते अर्ध्यते इत्युक्ते प्रार्थ्यते इति कस्मात् कारणात् प्रार्थ्यते अभ्युदय निःश्रेयस पुरुषार्थप्रयोजनं सर्वैः जनैः याच्यते सर्वे जनाः किं कुर्वन्ति अभ्युदयार्थं प्रार्थयन्ति निःश्रेयसार्थं प्रार्थयन्ति निःश्रेयसः इत्युक्ते निश्चितेन श्रेयः इति निश्चयः तत्र श्रेयः निःश्रेयस इत्युक्ते मोक्षः इत्येव अभ्युदये अभ्युदयमार्गे मोक्ष तत् सर्वदा सुखमेव ददाति इति न अभ्युदयमार्गे वयं गच्छामः चेत् स मार्गः सर्वदा सुखमेव यच्छति इति तत्र किमपि नियमः नास्ति परन्तु निःश्रेयसः निःश्रेयसमार्गे गच्छामः चेत् तत्र सर्वदा किमपि अल्पमप्यस्य धर्मस्य किं त्रायते महतो भया स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् इति अस्माभिः दृष्टः अतः अस्मिन् निःश्रेयसमार्गे सर्वदा सुखमेव भवति इति अभ्युदय निःश्रेयसार्थं जनैः अर्ध्यते प्रार्थ्यते इति जनार्दनः इति शङ्कराचार्याणाम् अत्र व्याख्या वर्तते एवं हे जनार्दन भूयः कथय भूयः पुनः कथय त्वं कथय कस्मात् कारणात् यतः हि यतः अमृतं शृण्वतः मे तृप्तिः नास्ति इति शृण्वतो नास्ति मे अमृतम् इति अत्र अन्वयं पश्यामः चेत् अमृतं शृण्वतः अमृतम् इत्युक्ते अमृततुल्यं वचनम् अमृतवाक्यानि अमृततुल्यानि वाक्यानि अमृतं शृण्वतः मे तृप्तिः नास्ति मम तृप्तिः नास्ति इति अमृतम् इत्युक्ते वयं क्षीरसागरमथनसमये यत् अमृतं प्राप्तं तत् अमृतम् इति न स्वीकर्तव्यम् अत्र अमृतशब्देन ज्ञानमेव अमृतं खलु वेदान्तशास्त्रे ज्ञानमेव अमृत
अमृतत्वाय कल्पते, सुमृतत्वाय कल्पते इत्युक्ते ज्ञानेन एव अमृतत्वाय कल्पते, न तु किमपि यज्ञादिकं कृत्वा देवलोकं गत्वा देवलोकं प्राप्य तत्र किमपि अमृतपानं कुर्मः, किञ्चित् कालं यावत् सुखेन तत्र स्थास्यामः पुनः आगच्छामः खलु. एवं तत् नामधारि संस्कृतम् इति कश्चित् व्याख्याकारः तत्रैव, यदि वयं रामसुखदासमहाशयस्य व्याख्यां पश्यामः चेत् नामधारि नामधारि अमृतम् इति लिखन्ति ते. तत् अमृतं यत् देवलोके प्राप्यते तत् केवलं नामधारि अमृतं, वास्तवम् अमृतं किम् इत्युक्ते ज्ञानेन यत् अमृतत्वं प्राप्यते तदेव अमृतम् इति श्रीकृष्णः यद् वदति इदानीं तत् अमृततुल्यं. तत् एतं आलम्बनानि अधिकृत्य इदानीं वदति खलु, आलम्बनं मार्गे पुरतः स्थापयित्वा तत्त्वं किम् इति अन्वेष्टव्यं खलु. आलम्बनम् एव सत्यं न, आलम्बनं पुरतः स्थापयित्वा आलम्बनम् अथवा आलम्बनीकृत्य तत् वस्तु आलम्बनीकृत्य पुनः तत्त्वम् अन्वेष्टव्यम् इति, तत्त्वान्वेषणे एव अमृतं अमृतत्वं प्राप्यते इति. एवं भूयः कथय तृप्तिर्हि अमृतं, तृप्तिर्हि शृण्वतो नास्ति मे अमृतम्. अत्र साधारण अमृतस्य विषये अपि प्रायः अलं प्रत्ययः भविष्यति, भोजनविषये यथा अलं प्रत्ययः भविष्यति, अमृतं यत्किञ्चित् पानमेव वर्तते चेत् पानपात्रं वर्तते, पानं वर्तते, किञ्चित् यावत्पर्यन्तं तत्र उदरे स्थानं वर्तते तावत्पर्यन्तं पिबामः. एव अत्र एवं नास्ति, अत्र अलं प्रत्ययः इति न भवति, तृप्तिः नास्ति मम इति अत्र अर्जुनः वदति. अत्र विषयः कः, अत्रापि विभूति शक्तिः इति शब्दद्वयम् अत्रापि अस्मिन् श्लोके अपि प्रयुक्तमस्ति, विस्तरेण आत्मनो योगं विभूतिञ्च. यस्मिन्नर्थे श्रीकृष्णः तत् शब्दद्वयम् उपयुक्तवान् तस्मिन्नेव अर्थे अर्जुनस्य प्रश्नाः अपि सन्ति. अनन्तरश्लोकं पठतु श्रीनिवास. एकोनविंशतितमः श्रीभगवान् उवाच. तथैव श्रीभगवानुवाच, हन्त ते कथयिष्यामि दिव्याह्यात्मविभूतयः, प्राधान्यतः कुरुश्रेष्ठ नास्त्यन्तो विस्तरस्य मे. ओके, हन्त ते कथयिष्य, अत्र हन्त ते कथयिष्यामि दिव्याः, दिव्याः हि आत्मविभूतयः इति एकमेव पदं, दिव्याः हि आत्मविभूतयः, प्राधान्यतः कुरुश्रेष्ठ, हे कुरुश्रेष्ठ इति पुनः सम्बोधनं, नास्ति अन्तः विस्तरस्य मे, मे विस्तरस्य अन्तः नास्ति. यद्यत् अल्पं भवति तस्य तस्य अन्तः, यत् अन्तवद् भवति, यत् किं यत् साकारं सगुणं भवति, यत् वस्तु साकारं सगुणं भवति तस्य विस्तरः अल्पमेव भवति, तस्य अन्तः दृश्यते. साकारः भगवान् आकाशे वर्तते, कुत्रचित् सिंहासने तिष्ठति इति वयं वदामः चेत् सः महान् शक्तिशाली भवतु तथापि तस्य विस्तरस्य अन्तः भवति अनन्त. यदि वयम् अनन्तमिति वदामः, यदि वयं किं तत्र निर्गुणमिति वदामः, निर्गुणे निराकारे निर्गुणे तत्र अन्तः एव न भवति, सर्वाणि रूपाणि निर्गुणस्य रूपाणि एव. यत् सगुणं भवति साकारं भवति तस्यैव परिमितानि सीमितानि भवन्ति तस्य रूपाणि, परन्तु यत् निर्गुणं भवति यत् निराकारी भवति तस्य रूपाणि सर्वाणि रूपाण्यपि तस्यैव इति. हन्त, हन्तशब्दस्य कः अर्थः, हन्त शब्देन इति अनुमतौ इति, हन्त मधुसूदनसरस्वती लिखति हन्त इति अनुमतौ इति लिखन्ति. हन्त, हन्तशब्देन अत्र अमरकोशादपि एकं वाक्यमस्ति, हन्त हर्षे अनुकम्पायाम् इति, हन्त हर्षे अनुकम्पायाम्, हर्षं हर्षसूचना हर्षसूचकमस्ति, अनुकम्पासूचकमपि अस्ति इति. अत्र अनुकम्पा इति न हर्षसूचकम्, अयम् उत्तमः विद्यार्थी, अहम् अयम् अर्जुनः उत्तमः श्रोता अथवा उत्तमः विद्यार्थी, जिज्ञासुः इति उत्तमविज्ञार्थी विद्यार्थी इति न जिज्ञासुः, अर्जुनः उत्तमजिज्ञासुः, आर्जवं वर्तते मन तस्मिन् आर्जवं वर्तते, अत एव श्रीकृष्णः अपि अत्यन्तं तुष्टः. हन्त इति अत्र हर्षसूचकं वचनम् इति,
हन्त अव्ययम् सामान्य अत्र सन्दर्भानुसारेण अपि हन्त इति हन्तशब्देन अनुकम्पा दृश्यते. कदा कुत्रचित् यदि करुणरस सन्दर्भे करुणारससन्दर्भे तत्र वयं यदा भवभूतिकाव्येषु वा तत्र कुत्रचित् अन्यत्र करुणरसः करुणरसस्य तत्र प्रकटनं भवति तत्र हन्त हन्त इति शब्दस्य शब्दं वयं द्रष्टुं शक्नुमः. अत्र अस्मिन् सन्दर्भे हर्षसूचकं हन्त ते कथयिष्यामि अर्जुनम् इदानीम् आश्वासयति अहं त्वां तुभ्यं कथयिष्यामि. दिव्याः हि दिव्याः इत्युक्ते प्रसिद्धाः प्रसिद्धाः सर्वाः तत्र विभूतयः वक्तव्याः इति चेत् समयः अनन्तकालस्य अपेक्षा भवति. अतः कानिचन एव वदिष्यामि. यानि रूपाणि यानि वस्तूनि ध्यानार्थम् उपयुक्तानि भवन्ति तानि अहं वदिष्यामि इति. त्वं ध्यानं कर्तुम् इच्छसि त्वं न त्वम् इफ् अर्जुनः नास्ति चेत् अन्यः साधकः. मन्दबुद्धीनां विषये उत्तमः उत्तमाधिकारी किम् उत्तमाधिकारी नवमाध्याये उक्तप्रकारेण शास्त्रार्थं ज्ञात्वा सः ज्ञानी भवति. परन्तु मन्दबुद्धयः अनेके सन्ति अस्मादृशाः सन्ति खलु. न केवलं तत् प्रेमवशादपि यथा मधुसूदनसरस्वतीमहाशयः यद्यपि ज्ञानी आसीत् प्रेमवशात् भगवतः भक्तः आसीत् खलु. भगवतः इत्युक्ते बालमुकुन्दमिति बालमुकुन्दस्य भक्तः आसीत् खलु. एवं विभूतयः सर्वाः अपि प्रसिद्धाः एव प्रसिद्धाः विभूतयः अहं कथयिष्यामि. विभूतयः न विभूतयः कथयिष्यामि इति न विभूतिः कथयिष्यामि. विभूतिः इति द्वितीय बहुवचनं विभूतिशब्दस्य. विभूतयः इति केवलं बहुवचनं द्वितीय बहुवचनं विभूतिः विभूतिः वदिष्यामि इति. प्राधान्यतः कुरुश्रेष्ठ हे कुरुश्रेष्ठ इति पुनः पश्यामः. हन्त ते कथयिष्यामि दिव्याः प्रसिद्धाः हि हि यस्मात् मम विभूतयः अनन्ताः तस्मात् इति. हि इत्युक्ते यस्मात् यस्मात् इत्युक्ते यस्मात् मम विभूतयः अनन्ताः तस्मात् अहं प्राधान्यतः ध्यानार्थं यानि यानि उपयुक्तानि भवन्ति तानि अहं कथयिष्यामि. यत्र येषु येषु भावेषु अथवा येषु येषु वस्तुषु अथवा येषु येषु रूपेषु मम शक्तिः वा मम तेजः वा मम तेजसः अथवा शक्तेः वा उत्कृष्टं तत्र प्रकटनं दृश्यते. यत्र यत्र मम उत्कृष्टगुणाः प्रकटिताः तानि रूपाणि अहं वक्ष्यामि इति. यथा उदाहरणतया हनुमान् स्वीकरोतु. बुद्धिर्बलं यशो धैर्यं निर्भयत्वम् अर्वगता इत्येवं वदामः खलु. तानि सर्वाणि तत्र हनुमति प्रकटितानि तत्र दृश्यन्ते. एवमेव अन्ये जनाः अपि सन्ति अन्ये जनाः अनेके सन्ति खलु. ते सर्वे अपि तत्र आलम्बनरूपेण स्वीकर्तुं योग्याः एव इत्यत्र विषयः. प्राधान्यतः कुरुश्रेष्ठ प्रधानभूताः प्राधान्यतः इत्युक्ते प्रधानभूताः काश्चित् अहं वदिष्यामि काश्चित् विभूतिः अहं वदिष्यामि. नास्ति अन्तः विस्तरस्य मे विस्तरस्य मम विस्तरस्य मम विस्तरः इत्युक्ते एक्स्पेन्स् इति आङ्ग्लभाषायां वदामः खलु. एक्स्पेन्स् तत्र विस्तरः अथवा विस्तारः तस्य अन्तः नास्ति. अन्तः यथा मया इदानीमेव उक्तं सगुणसाकारस्यैव अन्तः भवति. निर्गुणनिराकारस्य कदापि तत्र अन्तः न भवति इति. अत्र किं द्रष्टव्यम्? अत्र अन्यः एकः विषयः मन्तव्यः. आलम्बनेषु एव तत्र तृप्तिः भवति चेत् ज्ञानं न सिद्ध्यति. ज्ञानं न सिद्ध्यति इत्युक्ते तत्रैव तिष्ठति मनुष्यः साधकः. आलम्बने एव अथवा विभूतिषु एव सन्तुष्टो भूत्वा न स्थातव्यम्. अपि तु विभूतिं केवलम् आलम्बनरूपेण एव स्वीकृत्य निर्गुणस्वरूपं तत्र ज्ञेयं भवति. निर्गुणस्वरूपं ध्यातव्यं भवति. विभूत्यामेव मनुष्यः सन्तुष्टः भवति चेत् तत्र अद्वैतदृष्टिः न सिद्ध्यति. अतः विभूतिः केवलम् आलम्बनमेव इत्यपि अस्माभिः मनसि निधातव्यम्. प्राधान्यतः कुरुश्रेष्ठ नास्त्यन्तो विस्तरस्य मे. अथ व्याख्याकारः किम् अन्यत् लिखन्ति?
प्राधान्यतः यत्र यत्र प्रधाना या या विभूतिः इति शङ्कराचार्याः लिखन्ति, प्राधान्यतः का विभूतिः विस्तरेण तु कथनं कथम् अशक्यम्। ओके, अनन्तरं श्लोकं पठतु श्रीनिवास। अहम् आत्मा गुडाकेश सर्वभूताशये स्थितः। तथैव आचार्य, अहमात्मा गुडाकेश सर्वभूताय सर्वभूताशय स्थितः, अहमादिश्च मध्यं च भूतानामन्त एव च। अहम् आत्मा गुडाकेश, हे गुडाकेश इति सम्बोधनं, सर्व सर्वभूताशय स्थितः इति इत्यपि एक एव समासः। अहम् आदिः च मध्यं च भूतानाम् अन्तः एव च। हे गुडाकेश इति सम्बोधनम्। हे गुडाकेश, गुडाकेशशब्दस्य अर्थं पूर्वमपि आगतं वा आगतः वा अयं शब्दः गुडाकेश इति। गुडाका इत्युक्ते निद्रा, गुडाकाः गुडाकायाः ईशः इत्युक्ते गुडा निद्र जितनिद्रः इति, सर्वदा निद्रावस्थायां स्थितः इति न। गुडाकेश इत्युक्ते निद्र जितनिद्रः, जितनिद्रः इत्युक्ते अलर्ट्, सर्वदा अलर्ट्, जागरूकः, सर्वदा जागरूकः, तमोगुणं जितवान् इति, तमोगुणवर्जितः इति। तत्रापि कश्चित् व्याख्याकारः एवं लिखति जितनिद्रः इति शङ्कराचार्याः लिखन्ति, तत्र गुडाकेश जितनिति इति ध्यानसामर्थ्यं ध्यानसामध्यान्यानि कार्याणि, कुत्र अन्यः व्याख्याकारः लिखितवान् तत्र तमोगुणं जितवान् इति, सोपि उत्तमः अर्थः। तमोगुण निद्रा इत्युक्ते तमोगुणस्य स्वभावमेव खलु, तमोगुणस्य प्रभावः एव खलु, अतः तमोगुणं जितवान्। हे गुडाकेश, अर्थात् त्वं सर्वदा ज्ञातुं योग्यः, सर्वदा समर्थः, सर्वदा अवगन्तुं योग्यः समर्थः इत्येवम्। अहम् आत्मा गुड, अहम् आत्मा, आत्मा इत्युक्ते प्रत्येगात्मा, सर्वेषां भूतानाम् अहमेव प्रत्येगात्मा, प्रत्येगात्मरूपेण अहमेव स्थितोऽस्मि इति। अर्थात् वयं वदामः खलु धियो यो नः प्रचोदयात् इति वदामः, भर्गो देवस्य धीमणि धियो यो नः प्रचोदयात् इति वदामः खलु, तदेव सा एव शक्तिः, तत्र सा एव शक्तिः प्रत्येगात्मा, प्रत्येगात्मारूपेण अहं सर्वेषां भूतानाम् आशये स्थितः इति। सर्वभूताशये स्थितः इत्युक्ते सर्वेषां भूतानाम् आशये, आशय शब्दस्य अर्थः कः? आशयशब्दस्य शङ्करानन्दभाष्ये वा कुत्रचित् उत्तमव्याख्या दृष्टा। आशे अत्र शङ्करानन्दमहाशयाः लिखन्ति आशेरते अस्मिन् इति आशयः, आ समन्तात् शेते, शेते इत्युक्ते यथा निद्रां कुर्वन्ति जनाः एवं शेते। किं शेते तत्र? वयं विद्या, अत्र किं शेते इत्युक्ते विद्या कर्म वासनानाम् आशयः इति। अस्माकं विद्या अर्थात् उपासनानि, कर्म यानि कर्माणि कृतानि, एवमेव वासनाः, ते सर्वे अपि तत्र अस्माकं हृदि वसन्ति खलु, अत्र बुद्धिगुहायामेव। आशयशब्दस्य किम्? आशयशब्दस्य आब्जेक्टिव् इति न स्वीकरणं, भवताम् आशयः कः इति वदामः चेत् आब्जेक्टिव् किं, वाट् इस् युवर् इण्टेन्शन् इति वदामः, एवं न। आशयः इत्युक्ते जलाशयः इति वदामः, जलस्य आशयः कुत्रचित् किमपि अन्यस्य आशयः इति। अत्र विद्या कर्म वासनानाम् आशयः इति अर्थः। बुद्धिगुहा इत्यपि वदामः खलु वेदान्तशास्त्रे, बुद्धिगुहा अन्तःकरणम् इति वदामः, अन्तःकरणे एव अस्माकम् उपासनानि, अस्माकं कर्माणि, अस्माकं वासनाः सर्वाः तत्रैव, सर्वाण्यपि तत्रैव सन्ति खलु, तत्रैव तेषां सर्वेषामपि आशयः वत्, यथा जलाशयः जलस्य स्थापनार्थम् आशयः भवति, तत् स्टोर् हौस् रूपेण भवति, एवमेव अस्माकम् अन्तःकरणमेव अस्माकं कर्मणां सर्वेषाम्, अस्माकम् उपासनानां सर्वेषाम् आशय वासनाः सर्वाः अपि तत्रैव वसन्ति इति। अत्र सर्वभूताशयस्थितः इत्युक्ते सर्वेषां भूतानाम् आशये इत्युक्ते हृदि स्थितः, अहमेव स्थितः,
अहमेव स्थितः इत्युक्ते तेषां सर्वेषामपि किं तत्र किं तत्र धियो प्रचोदकः धियो यो न प्रचोदयात् इत्युक्तरीत्या प्रचोदकः तत्र सर्व सर्व सत्तास्फुरणरूपेण स्थितः अन्तःकरणे सत्तास्फुरणरूपेण अन्तःकरणे प्रतिबिम्बितं प्रतिबिम्बितं प्रतिबिम्बितो भूत्वा वर्तते इति अन्तःकरणे एव प्रतिबिम्बितो भूत्वा परमात्मा वर्तते इति अन्तःकरण परमात्मप्रतिबिम्बवशादेव खलु जीवः इति वदामः अन्तःकरण अन्तःकरणावच्छिन्नं चैतन्यं जीवः इति वदामः अन्तःकरणावच् मायावच्छिन्नं चैतन्यम् ईश्वरः इति मायया च चैतन्यं यदा अवच्छिन्नं भवति तदा ईश्वर इति शब्दः प्रयुक्तः अन्तःकरणावच्छिन्नं चैतन्यं जीवः इति अन्तःकरणे यदा अन्तःकरणेन अवच्छिन्नं भवति अथवा अन्तःकरणे प्रतिफलितं भवति अन्तःकरणप्रतिबिम्बितमपि जीवः इति वदामः एवम् अत्र तस्मिन् विषये अपि बहवः तत्र विकल्पाः सन्ति विकल्पाः इत्युक्ते सो मेनि डिफरेन्स् आफ् ओपिनियन् तत्र एक एव जीवः वर्तते वा अनेके जीवाः वर्तन्ते वा इति एकजीववादः अनेकजीववादः इत्येवं सर्वमपि तत्र वादग्रन्थेषु दृश्यते परन्तु साधकानां कृते अस्माकम् अस्मादृशानां साधकानां कृते इदमेव अलम् इति मन्ये तत्र विवादं तत्र ज्ञातव्यं चेत् शास्त्रम् इतः अपि उत्कृष्टरूपेण ज्ञातव्यं चेत् शास्त्रं ज्ञातव्यं चेत् अस्माभिः अद्वैतसिद्धिः इत्यादिग्रन्थाः पठितव्याः भवन्ति सर्वभूताशये स्थितः सर्वेषां भूतानां आशये हृदये अन्तःकरणे प्रतिबिम्बरूपेण वा चैतन्यरूपेण वा प्रत्यगात्मरूपेण अहम् अन्तर्यामि इत्यपि शब्दः वर्तते अन्तः स्थित्वा यमयति इति अन्तर्यामि शब्दस्य अर्थः कः अन्तः स्थित्वा यमयति प्रचोदयति नियमयति इत्येवं सर्वभूताशये स्थितः इति अस्मिन् एवं रूपेण त्वं चिन्तय इति अन्तर्यस्य साधकस्य किञ्चिदिव अन्तर्मुखदृष्टिः वर्तते सः एवं चिन्तयितुं शक्नोति परमात्मा एव मम आत्मा इत्युक्ते परमात्मनः तत् अभिन्नः सर्वभूताशये स्थितः मम अन्तःकरणे यत् वर्तते तत् परमात्मा एव इति उत्तमसाधकः चिन्तयितुं शक्नोति ध्यातुं शक्नोति परन्तु एवं कर्तुं यस्य शक्तिः नास्ति तद्विषये पुनः वदति श्रीकृष्णः अहमेव सर्वेषां भूतानाम् आदिः अर्थात् उत्पत्तिकारणम् अहम् आदिश्च मध्यञ्च अहमेव उत्पत्तिकारणं स्थितिकारणम् एवमेव लयकारणमिति तैत्तिरीयोपनिषदि एकं वाक्यं वर्तते खलु यतो वा इमानि भूतानि जायन्ते ये न जातानि जीवन्ति यत् प्रयन्त्यभिसंविशन्ति इति वदन्ति खलु तत् ब्रह्म इत्युक्ते तत् चैतन्यमेव सर्वेषां भूतानां प्रकटनार्थं तत्र आदिकारणं तदेव स्थितिः अपि स्थितिकारणमपि तदेव भूतानि जायन्ते किञ्चित् कालं यावत् भवन्ति किञ्चित् कालम् अनन्तरम् प्रलीयन्ते एवं भवति खलु भूतानि इत्युक्ते न केवलं सर्वाणि प्राणे सर्वे प्राणिनः इति न पञ्चभूतानि अपि स्वीकर्तुं शक्नुमः पञ्चभूतानि सर्वाणि भूतान्यपि पञ्चभूतेभ्यः एव शरीराणि सर्वाणि उत्पन्नानि परन्तु न केवलं शरीराणि अपि तु पञ्चभूतान्यपि सर्वेषां भूतानाम् अत्र भूतानाम् आशयः इति तत्र नास्ति वायोः आशयः वर्तते वा इति पुराणेषु यदि वायुदेवं पश्यामः चेत् तस्य आशयः वर्तते परन्तु यद्वयं केवलं भूतानि स्वीकुर्मः चेत् तत्र आशयः वर्तते इति न वक्तुं शक्नुमः एनिवे अहम् आदिश्च मध्यञ्च अत्र किं भूतानि सर्वे प्राणिनः इति स्वीकुर्मः चेत् तदेव अलम् इति मन्ये अहम् आदिश्च मध्यञ्च सर्वेषां भूतानाम् अहमेव आदिः अर्थात् उत्पत्तिकारणं स्थितिकारणं लयकारणम् अहमेव एवम् अपि ध्यातुं शक्नोषि त्वाम् इति त्वम् एवं ध्यातुं शक्नोषि ध्यानार्थमेव सर्वाणि इदानीं वदति खलु श्रीकृष्णः उत्तमाधिकारी सर्वेषु अन्तःकरणेषु स्थितः एव परमात्मा इति चिन्तयितुं शक्नोति एवं सर्वत्र सर्वेषु अन्तःकरणेषु एवम् अस्ति इति यः चिन्तयितुं न शक्नोति सः किं कर्तुं शक्नोति सर्वेषां भूतानाम् आदिः सर्वेषां प्रपञ्चस्य आदि स्थिति अन्तः सर्वेषां कारणं परमात्मा एव इति ध्यानं कर्तुं शक्नोति
एवमपि ध्यातुं न कर्तुं शक्नोति. अनन्तरं स्थूलरूपाणि अपि वदति, अग्रे अग्रे गत्वा आदित्यानाम् अहं विष्णुः इति स्थूलरूपाणि अपि अग्रे वक्ष्यति श्रीकृष्णः. तत् अनन्तरकक्ष्यायां वयं द्रक्ष्यामः. यदि यः कश्चित् प्रश्नः वर्तते वा? बहु धन्यवादाः आचार्य. प्रश्नाः न सन्ति अधिकं. हरिः ओं तत्सत्.